सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कश्चन राजा वैराग्यं प्राप्य सन्न्यासी जातः। भिक्षाटनसमये काचित् माता तस्मै भिक्षारूपेण 3 तण्डुलकणान् दत्तवती। तदा सः सन्न्यासी आश्चर्येण अपृच्छत्, आर्ये, एतैः 3 तण्डुलकणैः पाकः कर्तुं न शक्यः, अतः स्पष्टं यत् एते विशिष्टोद्देशेन दत्ताः इति। ते उद्देशाः के इति। तदा माता अवदत्, भवान् पूर्वं राजा आसीत् इति भवतः मुखदर्शनात् एव ज्ञायते। 3 अंशान् ज्ञापयितुं मया 3 तण्डुलकणाः दत्ताः इति। ते 3 अंशाः के? सन्न्यासी अपृच्छत्। पूर्वं प्रासादे यथा तथैव भवता सर्वदा सुरक्षिततया स्थातव्यम् इति प्रथमः अंशः। प्रासादे इव प्रतिदिनं भवता रुचिपूर्णं भोजनं करणीयम् इति अंशः द्वितीयः। प्रासादे इव अन्यत्र अपि भवान् सुखनिद्रां प्राप्नुयात् इत्ययं तृतीयः अंशः। अहम् इदानीं प्रासादे नास्मि खलु, अतः एते अंशाः जीवने कथं पालयितुं शक्याः मया? राजा अपृच्छत्। कामक्रोधलोभमोहादयः शत्रवः यदि भवता दूरे स्थाप्येरन् तर्हि भवतः सुरक्षितता सिद्धा। प्रतिदिनं परिश्रमः, योगाभ्यासः इत्यादयः नियततया कृताः चेत् महती बुभुक्षा बाधते। तदा शुष्का रोटिका अपि परमस्वादुतया भासते। अतः प्रतिदिनं सम्यक् बुभुक्षा यथा प्राप्येत तथा परिश्रमः करणीयः। यदा शरीरश्रमः अधिकः भवेत् तदा एव सुखनिद्रा प्राप्येत। अतः शरीरश्रमः भवतः अधिकः भवेत् सर्वदा। अम्बा, उत्तमा नीतिः उत्कृष्टेन क्रमेण ज्ञापिताः भवत्या इति उक्त्वा तां कृतज्ञतापूर्वकं नमस्कृत्य ततः अग्रे गतवान् सन्न्यासी।